ॐ श्री गणेशाय नमः। अथ श्री केदार कवचम्। श्रीरवलनाथाय नमः। अथ ध्यानम्। केयूरादिविभूषितः करतले रत्नांकितः सुन्दरम् नानाहारविचित्रपन्नगयुतैर् हेमाम्बरैर्मण्डितम् हस्ताभ्यां घृतखड्गपात्रडमरू शूलं सदा बिभ्रतम् वाजीवाहनदैत्यदर्पदलनं केदारमीशं भजे। अथ कवचम्। केदारः पूर्वतः पातु चाग्नेयां रवलेश्वरः दक्षिणे वारिजाच्छस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गंगाधरः पातु धरायाश्च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चात् अंगेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालम्बे रक्ष्य भगवन् भ्रूमध्ये मेदनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयोः कीर्तिवर्धनः कुण्डलीनां कपोलोश्च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धो स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरूधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावाशो कटे मध्ये कपालभृत् गुह्ये गुह्यनिवासश्च उरुभ्याम् उक्षवाहनः जानवोर्जहनुसुताधारी जङ्घयो जङ्गनोर्बलेन् गुल्फयो गूढकर्तात्मा पादयोः पदवन्दितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मेखङ्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महाणवे महादुर्गे अग्निचोरभयेषु च शस्त्रछत्रेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदे रक्ष मां गिरिवाशकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ते शृण्वते वाणी सर्वपापैः प्रमुच्यते। केदारः पूर्वतः पातु चाग्नेयां रवलेश्वरः दक्षिणे वारिजाच्छस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गंगाधरः पातु धरायाश्च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चात् अंगेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालम्बे रक्ष्य भगवन् भ्रूमध्ये मेदनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयोः कीर्तिवर्धनः
कुण्डलीनां कपोलोश्च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धो स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावाशो कटिमध्ये कपालभृत् गुह्ये गुह्यनिवासश्च उरुभ्याम् उक्षवाहनः जानवोर्जहनुसुताधारी जङ्घयो जङ्गनोर्बलेन् गुल्फयो गूढकर्तात्मा पादयोः पदवन्दितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मेखङ्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महाणवे महादुर्गे अग्निचोरभयेषु च शस्त्रछत्रेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदे रक्ष मां गिरिवाशकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ते शृण्वते वाणी सर्वपापैः प्रमुच्यते केदारः पूर्वतः पातु चाग्नेयां रवलेश्वरः दक्षिणे वारिजाच्छस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेश्श्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायाश्च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चात् अङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालम्बे रक्ष्य भगवन् भ्रूमध्ये मेदनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयोः कीर्तिवर्धनः कुण्डलीनां कपोलोश्च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धो स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावाशो कटिमध्ये कपालभृत् गुह्ये गुह्यनिवासश्च उरुभ्याम् उक्षवाहनः जानवोर्जहनुसुताधारी जङ्घयो जङ्गनोर्बलेन् गुल्फयो गूढकर्तात्मा पादयोः पदवन्दितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मेखङ्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महाणवे महादुर्गे अग्निचोरभयेषु च शस्त्रछत्रेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदे रक्ष मां गिरिवाशकः य इदं कवचं दिव्यं
केदारस्य महात्मनः पठन्ते शृण्वते वाणी सर्वपापैः प्रमुच्यते। केदारः पूर्वतः पातु चाग्नेयां रबलेश्वरः दक्षिणे वारिजाच्छस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायाश्च त्रिविक्रमः एवं 10 दिशो न्यस्य पश्चात् अङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालम्बे रक्ष्य भगवन् भ्रूमध्ये मेदनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयोः कीर्तिवर्धनः कुण्डलीनां कपोलोश्च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धो स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभृत् गुह्ये गुह्यनिवासश्च उरुभ्याम् उक्षवाहनः जानवोर्जहनुसुताधारी जङ्घयो जङ्गनोर्बलेन् गुल्फयोः गूढकर्तात्मा पादयोः पदवन्दितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मेकङ्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महाणवे महादुर्गे अग्निचोरभयेषु च शस्त्रछत्रेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदे रक्ष मां गिरिवाशकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ते शृण्वते वाणी सर्वपापैः प्रमुच्यते। केदारः पूर्वतः पातु चाग्नेयां रबलेश्वरः दक्षिणे वारिजाच्छस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायाश्च त्रिविक्रमः एवं 10 दिशो न्यस्य पश्चात् अङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालम्बे रक्ष्य भगवन् भ्रूमध्ये मेदनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयोः कीर्तिवर्धनः कुण्डलीनां कपोलोश्च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धो स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावासो कटिमध्ये कपालभृत्
गुह्ये गुह्यनिवासश्च उरुभ्याम् उक्षवाहनः जानवोर्जहनुसुताधारी जङ्घयो जङ्गनोर्बलेन् गुल्फयो गूढकर्तात्मा पादयोः पदवन्दितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मेकङ्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महाणवे महादुर्गे अग्निचोरभयेषु च शस्त्रछत्रेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदे रक्ष मां गिरिवाशकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ते शृण्वते वाणी सर्वपापैः प्रमुच्यते केदारः पूर्वतः पातु चाग्नेयां रबलेश्वरः दक्षिणे वारिजाच्छस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायाश्च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चात् अङ्केषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालम्बे रक्ष्य भगवन् भ्रूमध्ये मेदनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयोः कीर्तिवर्धनः कुण्डलीनां कपोलोश्च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धो स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरूधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावाशो कटिमध्ये कपालभृत् गुह्ये गुह्यनिवासश्च उरुभ्याम् उक्षवाहनः जानवोर्जहनुसुताधारी जङ्घयो जङ्गनोर्बलेन् गुल्फयो गूढकर्तात्मा पादयोः पदवन्दितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मेकङ्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महाणवे महादुर्गे अग्निचोरभयेषु च शस्त्रछत्रेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदे रक्ष मां गिरिवाशकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ते शृण्वते वाणी सर्वपापैः प्रमुच्यते केदारः पूर्वतः पातु चाग्नेयां रबलेश्वरः दक्षिणे वारिजाच्छस्तु नैऋत्यां रक्षसूदनः पश्चिमे पन्नगेश्च वायव्यां दैत्यनाशकः उत्तरे उत्तरेशश्च ईशान्याम् ईश एव च ऊर्ध्वं गङ्गाधरः पातु धरायाश्च त्रिविक्रमः एवं दश दिशोऽन्यस्य पश्चात्
अङ्गेषु विन्यसेत् शिखायां रेणुकानाथो मस्तके भाललोचनः भालम्बे रक्ष्य भगवन् भ्रूमध्ये मेदनीपतिः नेत्रयोर्ज्योतिनाथश्च कर्णयोः कीर्तिवर्धनः कुण्डलीनां कपोलोश्च नासिकां विघ्ननाशनः ओष्ठद्वयो उमानाथो दन्तयोर्धरणीधरः जिह्वायां वेदजिह्वश्च हनुश्च हनुमत्प्रियः ग्रीवायां नीलकण्ठश्च स्कन्धो स्कन्दप्रियङ्करः बाहो शस्त्रभृतां श्रेष्ठो हस्ते डमरुधारकः हृदयं विश्वनाथश्च उदरं मे जनप्रियः नाभिं पातु गुहावाशो कटिमध्ये कपालभृत् गुह्ये गुह्यनिवासश्च उरुभ्याम् उक्षवाहनः जानवोर्जहनुसुताधारी जङ्घयो जङ्गनोर्बलेन् गुल्फयोः गूढकर्तात्मा पादयोः पदवन्दितः नखेषु रोमकूपेषु व्यापकः सर्वसन्धिषु अग्रतः पातु मेकङ्गी पृष्ठतः पातु शूलवान् पातु मां पात्रधारी च वातपित्तकफादिषु जले जलधरः पातु स्थले स्थाणुः सनातनः महाणवे महादुर्गे अग्निचोरभयेषु च शस्त्रछत्रेषु यो रक्षेत् रत्नासुरनिबर्हणः सुप्तिप्रमादविपदे रक्ष मां गिरिवाशकः य इदं कवचं दिव्यं केदारस्य महात्मनः पठन्ते शृण्वते वाणी सर्वपापैः प्रमुच्यते।